चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष मा चन्द्रशेखर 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 पाहि मा चन्द्रशेखर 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 रक्ष मा रत्नसानुशरासनं रजतादृशृङ्गनिकेतनं शिञ्जिनी कृतपन्नगेश्वरमच्युतानलसायकं क्षेप्रदाघ्रपुरत्रिं त्रिदिवालयैरभिवन्दितं चन्द्रशीखरमाश्रये मम किं करिष्यति वै पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितम् काललोचनजातपावकदग्धमन्मथ विग्रहम् भस्मदीर्घीवरं भवनाशनं भवमान्य चन्द्रशीकरमाश्रये मम किङ्करिष्यति वै यमः मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरम् पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुभम् देवसिन्धुतरङ्गश्रीखर सीक्तशुभ्रजटाधरम् चन्द्रशीखरमाश्रये मम किं करिष्यति वै यमः यक्षराजसखम् भगाक्षहरं भुजङ्गविभूषणम् शैलराजसुता परिष्कृतचारुवामकळे वरम् क्ष्वेडनीलगणं परश्वसधारणं मृगधारणम् चन्द्रशेखरमाशये मम किङ्करिष्यति वै यमः कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणम् दक्षयघ्नविनाशनं त्रिगुणात्मकं त्रिविलोचनं भोक्तिमोक्तिफलप्रदं सकलाघसङ्घनिवारणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदंबरं सर्वभूतपतिं परात् परमप्रमेयमनोत्तमं सोमवारुणभूभुदाशन सोमपानिखिराद्रतं चन्द्रशेखरमाश्रये मम किं करिष्यति वै विश्वसृष्टिविधायिनं पुनरेव पाल तत्परम् संहरन्तमपि प्रपञ्चमशेषणोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयोधसमन्वितं चन्द्रशीखरमाश्रये मम किं करिष्यति वै यमः मृत्युभीतमृकण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोदतामखिलाथसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः संसारसर्पदुष्टाना जन्तूनामविवेकिना चन्द्रशेखरपादाब्जस्मरणं परमोषधम् इति मार्कण्डेयकृतश्रीचन्द्रशेखराष्टकम्